अथ चतुष्षष्टितमोऽध्यायः। तुलाराशेः विशाखनक्षत्रस्य प्रथमचरणम्। शिव उवाच काम्पिल्यनगरे देवी क्षत्री वसति वै पुरा क्षात्रधर्मविहीनश्च वैश्यकर्मरतः सदा प्रत्यहं वैश्यधर्मेण व्ययं कुर्या दिने दिने तिलवर्मेति विख्यातः पत्नी तस्य च निष्ठुरा बहुद्रव्यं तदा तेन सञ्चितं तिलवर्मणा महालोभेन संयुक्तो धर्मचर्चा न कुत्रचित् पत्नी पुत्रैकठोरत्वात् दत्तं तस्मै न दीयते एवं बहुतिथे काले मरणं सर्पतस्तदा कुम्भीपाके महाघोरे यमदूतैस्तदा शिवे निक्षिप्तशृङ्खलैर्बद्ध्वा महती यातना ततः युगमेकं वरारोहे कष्टं भुक्त्वा सुदारुणं ततो भूत्स तदा देवी महिषो वृषभो हयः पुनश्च मानुषो भूत्वा तस्य भार्या च या पुरा विवाहिता च सा देवी तस्यां पुत्रो न जायते पुरा ह्येकोऽभवत् कन्या पुनः सूतेर्विवर्जिता रोगो भवति देहे च मध्ये मध्ये ज्वरोऽभवत् अस्य शान्तिं प्रवक्ष्यामि शृणु देवी वरानने कल्पवृक्षवरं कुर्यात् स्वाङ्गुष्ठपरिमाणकम् सुवर्णस्य महादेवी फलपञ्चदशस्य तु रौप्यस्य तु कृता वेदी फलपञ्चदशस्य तु तत्र वृक्षं समारोप्य फलपुष्पेण संयुतम् अष्टम्यां च चतुर्दश्यां नवम्यां च सुरेश्वरी तस्य वृक्षस्य वै मूले वृषकेतुं सुरेश्वरी सगनं देवमीशानम् अर्चयित्वा यथाविधिं यथाशक्ति वरारोहे गन्धधूपादिभिस्तथा साष्टाङ्गं दण्डवत् तत्र देवदेव क्षमापयेत् मन्त्रानेन भो देवी विसर्जनमथाचरेत् श्रीं नमः शिवाय देवाय शिवाय सततं नमः मम पूर्वकृतं पापं जन्म जन्म समुद्भवं तत्सर्वं क्षम्यतां देव देव्या सह महेश्वर ततो वै पूजयेद् विप्रं वेदब्रह्मस्वरूपिणं पट्टवस्त्राद्यलङ्कारैः विविधैर्मोदकैरपि ततो वृक्षं सवेदिं च कपिलां गां सवत्सकां ब्राह्मणाय ततो दद्यात् पूर्वपापविशुद्धये व्रतं मम महादेवी शिवरात्रिविशेषतः आजन्ममरणादेवी व्रतं कुर्यात् प्रयत्नतः एवं कृते महादेवी शीघ्रं पुत्रः प्रजायते रोगाः सर्वे क्षयं यान्ति वन्ध्या च लभते सुतं मृतवत्सा लभेत् पुत्रं चिरञ्जीविनमुत्तमम् इति चतुष्षष्टितमोऽध्यायः।